श्री गणेशकीलकस्तोत्र। दक्ष उवाच गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मंत्रादीनां विशेषेण सिद्धिदं पूर्णभावतः। मुद्गल उवाच कीलकेन विहीनाश्च मंत्रा नैव सुखप्रदाः। आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मंत्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः। कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद। विनियोगः। ओम अस्य श्री गणेश कीलकस्य शिवऋषिः अनुष्टुप् छन्दः श्री गणपतिर्देवता। ओम गं योगाय स्वाहा। ओम गं बीजं विद्या विद्याशक्ति गणपति प्रीत्यर्थे जपे विनियोगः। छन्दरिष्यादि न्यासाश्च कुर्यादादौ तथा परान् एकाक्षरस्यैव दक्ष षडङ्गानाचरेत् सुधीः। ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च चतुर्भुजविराजितं। शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते विद्या विद्यासमायुक्तं विभूतिभिरुपासितं। एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपं समाचरेत्। 21 वारं तु जपं कुर्यात् प्रजायते। ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत्। रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोऽस्तु ते। यदा देवादयः सर्वे कुण्ठिता दैत्यपः कृताः तदा त्वं तान् निहत्य स्मां करोषि वीर्यसंयुतान्। तथा मन्त्रा गणेशानां कुण्ठिताश्च दुरात्मभिः शापैश्च तान् स वीर्यास्ते कुरुस्व त्वं नमो नमः। शक्तयः कुण्ठितः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः स वीर्याश्च कृता विघ्नेश ते नमः। चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्डे स्मरणेन कृतं च ते। तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नपं स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः। ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशानां योगयुक्तानि ते नमः। इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवेव विघ्नेशाय नमो नमः। तथा मन्त्रा गणेशानां वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते। सर्वं सत्ता समायुक्तं मंत्रपूजादिकं प्रभो मम नाम्ना भवतु ते। वक्रतुण्डाय ते नमः। उत्कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धिप्रदा मन्त्रा भवन्तु तत्प्रसादतः। गणेशाय नमस्तुभ्यं हेरम्बाय एकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः। गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं त्वमन्त्राणाम् उत्कीलनकरं परं यः पठिष्यति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम्। एनं त्यक्त्वा गणेशस्य मंत्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः। सर्वसिद्धिकरं प्रोक्तं
कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर्मन्त्रजां सिद्धिमालभत् विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिं ते लेभिरे च प्रजापते एलः कीलकमाद्यं वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपूर्यां स भक्तराजो बभूवः शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्यतो गणेशदर्शनेनैव ज्योतिरूपो बभूवः दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शेव तन्मे वद कतूहलं पुण्यराशिः स्वयं साक्षान् रकादीन् महामहते अपश्यच्च कथं सोऽपि पापि दर्शनयोग्यकान् मुदगल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा एतत्ते कथितं सर्वं मेलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम् दक्ष उवाच गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः मुद्गल उवाच कीलकेन विहीनाश्च मन्त्रा नैव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद विनियोगः ॐ अस्य श्रीगणेशकीलकस्य शिवऋषिः अनुष्टुप् श्रीगणपतिर्देवताम् ॐ गं योगाय स्वाहा ॐ गं बीजं विद्याशक्तिगणपतिप्रीत्यर्थे जपे विनियोगः छन्दरिष्यादिन्यासाश्च कुर्यादादौ तथा परान् एकाक्षरस्यैव दक्षं षडङ्गानाचरेत् सुधीः ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणीविहीनं च चतुर्भुजविराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते विद्यासमायुक्तं विभूतिभिरुपासितम् एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पञ्चोपचारकैर्दक्ष ततो जपं समाचरेत् 21 वारं तु जपं कुर्यात् प्रजायते ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत् रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोऽस्तु ते यदा देवादयः सर्वे कुण्ठिता दैत्यपः कृताः तदा त्वं तान् निहत्य स्मां करोषि वीर्यसंयुतान् तथा मन्त्रा गणेशानां कुण्ठिताश्च दुरात्मभिः शापैश्च तान् स वीर्यास्ते कुरुस्व त्वं नमो नमः शक्तयः कुण्ठितः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः स वीर्याश्च कृता विघ्नेशते नमः चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्डे स्मरणेन कृतं च ते तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नपं स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः ब्रह्माणि योगहीनानि
जातानि स्मरणेन ते यदा पुनर्गणेशानां योगयुक्तानि ते नमः इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवेव विघ्नेशाय नमो नमः। तथा मन्त्रा गणेशानां वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः। उत्कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धिप्रदा मन्त्रा भवन्तु तत्प्रसादतः। गणेशाय नमस्तुभ्यं हेरम्बायेकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः। गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तु मन्त्राणाम् उत्कीलनकरं परं यः पठिष्यति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम्। एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः। सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर्मन्त्रजां सिद्धिमालभत्। विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिं ते लेभिरे च प्रजापते। एलः कीलकमाद्यं वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपूर्यां स भक्तराजो बभूवः। शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्यतो गणेशदर्शनेनैव ज्योतिरूपो बभूवः। दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शेव तन्मे वद कतूहलं। पुण्यराशिः स्वयं साक्षान् नरकादीन् महामहते अपश्यच्च कथं सोऽपि पापि दर्शनयोग्यकान्। मुदगल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो। स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा। एतत्ते कथितं सर्वं मेलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम्। दक्ष उवाच गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः। मुदगल उवाच कीलकेन विहीनाश्च मन्त्रा नैव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः। कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद। विनियोगः ओम अस्य श्री गणेशकीलकस्य शिवऋषिः अनुष्टुप् छन्दः श्री गणपतिर्देवता ओम गं योगाय स्वाहा ओम गं बीजं विद्या विद्याशक्ति गणपति प्रीत्यर्थे जपे विनियोगः छन्दरिष्यादि न्यासाश्च कुर्यादादौ तथा परान् एकाक्षरस्यैव दक्षं षडङ्गानाचरेत् सुधीः ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च
चतुर्भुज विराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते विद्यासमायुक्तं विभूतिभिरुपासितम् एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपं समाचरेत् 21 वारं तु जपं कुर्यात् प्रजायते ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत् रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोऽस्तु ते यदा देवादयः सर्वे कुण्ठिता दैत्यपः कृताः तदा त्वं तान् निहत्य स्मां करोषि वीर्यसंयुतान् तथा मन्त्रा गणेशानां कुण्ठिताश्च दुरात्मभिः शापैश्च तान् वीर्यास्ते कुरुस्व त्वं नमो नमः शक्तयः कुण्ठितः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः सवीर्याश्च कृता विघ्नेश ते नमः चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्डे स्मरणेन कृतं च ते तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नपं स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशानां योगयुक्तानि ते नमः इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवेव विघ्नेशाय नमो नमः तथा मन्त्रा गणेशानां वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः उत्कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धिप्रदा मन्त्रा भवन्तु तत्प्रसादतः गणेशाय नमस्तुभ्यं हेरम्बाय एकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तु मन्त्राणाम् उत्कीलनकरं परं यः पठिष्यति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम् एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर्मन्त्रजां सिद्धिमालभत् विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिं ते लेभिरे च प्रजापते एलः कीलकमाद्यं वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपूर्यां स भक्तराजो बभूवः शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्यतो गणेशदर्शनेनैव ज्योतिरूपो बभूवः दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शेव तन्मे वद कतूहलं पुण्यराशिः स्वयं साक्षान् नरकादीन् महामहते अपश्यच्च कथं सोऽपि पापि दर्शनयोग्यकान् मुदगल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा
एतत्ते कथितं सर्वं मेलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम्। दक्ष उवाच गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः। मुद्गल उवाच कीलकेन विहीनाश्च मन्त्रा नैव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद। विनियोगः ॐ अस्य श्रीगणेशकीलकस्य शिवऋषिः अनुष्टुप् छन्दः श्रीगणपतिर्देवता ॐ गं योगाय स्वाहा ॐ गं बीजं विद्या विद्याशक्तिगणपतिप्रीत्यर्थे जपे विनियोगः। छन्दरिष्यादिन्यासाश्च कुर्यादादौ तथा परान् एकाक्षरस्यैव दक्ष षडङ्गानाचरेत् सुधीः ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणीविहीनं च चतुर्भुजविराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते विद्यासमायुक्तं विभूतिभिरुपासितम् एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पञ्चोपचारकैर्दक्ष ततो जपं समाचरेत्। 21 वारं तु जपं कुर्यात् प्रजायते ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत्। रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोऽस्तु ते। यदा देवादयः सर्वे कुण्ठिता दैत्यपः कृताः तदा त्वं तान् निहत्य स्मां करोषि वीर्यसंयुतान् तथा मन्त्रा गणेशानां कुण्ठिताश्च दुरात्मभिः शापैश्च तान् स वीर्यास्ते कुरुस्व त्वं नमो नमः। शक्तयः कुण्ठितः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः स वीर्याश्च कृता विघ्नेश ते नमः। चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्डे स्मरणेन कृतं च ते तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः। ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशानां योगयुक्तानि ते नमः। इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवेव विघ्नेशाय नमो नमः। तथा मन्त्रा गणेशानां वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते। सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः। उत्कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धिप्रदा मन्त्रा भवन्तु तत्प्रसादतः। गणेशाय नमस्तुभ्यं हेरम्बाय एकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः। गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं त्वमन्त्राणाम् उत्कीलनकरं परं यः पठिष्यति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम्। एनं त्यक्त्वा गणेशस्य
मंत्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर्मन्त्रजां सिद्धिमालभत् विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मंत्रसिद्धिं ते लेभिरे च प्रजापते एलः कीलकमाद्यं वै कृत्वा मंत्रपरायणः गतः स्वानन्दपूर्यां स भक्तराजो बभूवः शस्त्रेको जडदेहेन ब्रह्माण्डमवलोक्यतो गणेशदर्शनेनैव ज्योतिरूपो बभूवः दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शेव तन्मे वद कतूहलं पुण्यराशिः स्वयं साक्षान् नरकादीन् महामहते अपश्यच्च कथं सोऽपि पापि दर्शनयोग्यकान् मुदगल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा एतत्ते कथितं सर्वं मेलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम् दक्ष उवाच गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः मुदगल उवाच कीलकेन विहीनाश्च मन्त्रा नैव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद विनियोगः ओम अस्य श्री गणेश कीलकस्य शिवऋषिः अनुष्टुप् छन्दः श्री गणपतिर्देवता ओम गं योगाय स्वाहा ओम गं बीजं विद्या विद्याशक्ति गणपति प्रीत्यर्थे जपे विनियोगः छन्दरिष्यादि न्यासाश्च कुर्यादादौ तथा परान् एकाक्षरस्यैव दक्षं षडङ्गानाचरेत् सुधीः ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च चतुर्भुजविराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते विद्या विद्यासमायुक्तं विभूतिभिरुपासितम् एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपं समाचरेत् 21 वारं तु जपं कुर्यात् प्रजायते ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत् रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराजनमोऽस्तु ते यदा देवादयः सर्वे कुण्ठिता दैत्यपः कृताः तदा त्वं तान् निहत्य स्मां करोषि वीर्यसंयुतान् तथा मन्त्रा गणेशानां कुण्ठिताश्च दुरात्मभिः शापैश्च तान् स वीर्यास्ते कुरुस्व त्वं नमो नमः शक्तयः कुण्ठितः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः स वीर्याश्च
कृता विघ्नेशते नमः। चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्डे स्मरणेन कृतं च ते। तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नपं स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः। ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशानां योगयुक्तानि ते नमः। इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवेव विघ्नेशाय नमो नमः। तथा मन्त्रा गणेशानां वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते। सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते। वक्रतुण्डाय ते नमः। उत्कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धिप्रदा मन्त्रा भवन्तु तत्प्रसादतः। गणेशाय नमस्तुभ्यं हेरम्बाय एकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः। गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं त्वमन्त्राणाम् उत्कीलनकरं परं यः पठिष्यति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम्। एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः। सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर्मन्त्रजां सिद्धिमालभत्। विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिं ते लेभिरे च प्रजापते। एलः कीलकमाद्यं वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपूर्यां स भक्तराजो बभूवः। शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्यतो गणेशदर्शनेनैव ज्योतिरूपो बभूवः। दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शेव तन्मे वद कतूहलं। पुण्यराशिः स्वयं साक्षान् रकादीन् महामहते अपश्यच्च कथं सोऽपि पापि दर्शनयोग्यकान्। मुदगल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो। स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा। एतत्ते कथितं सर्वं मेलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम्। दक्ष उवाच गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः। मुदगल उवाच कीलकेन विहीनाश्च मन्त्रा नैव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः। कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद। विनियोगः ओम अस्य श्री गणेश कीलकस्य शिवऋषिः अनुष्टुप् छन्दः श्री गणपतिर्देवता। ओम गं योगाय स्वाहा। ओम गं बीजं विद्या विद्याशक्ति गणपति प्रीत्यर्थे जपे विनियोगः। छन्दरिष्यादि न्यासाश्च
कुर्यादादौ तथा परान् एकाक्षरस्यैव दक्षं षडङ्गानाचरेत् सुधीः ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणीविहीनं च चतुर्भुजविराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते विद्यासमायुक्तं विभूतिभिरुपासितम् एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पञ्चोपचारकैर्दक्ष ततो जपं समाचरेत् 21 वारं तु जपं कुर्यात् प्रजायते ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत् रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोऽस्तु ते यदा देवादयः सर्वे कुण्ठिता दैत्यपः कृताः तदा त्वं तान् निहत्य स्मां करोषि वीर्यसंयुतान् तथा मन्त्रा गणेशानां कुण्ठिताश्च दुरात्मभिः शापैश्च तान् स वीर्यास्ते कुरुस्व त्वं नमो नमः शक्तयः कुण्ठितः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः स वीर्याश्च कृता विघ्नेश ते नमः चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्डे स्मरणेन कृतं च ते तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नपं स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशानां योगयुक्तानि ते नमः इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवेव विघ्नेशाय नमो नमः तथा मन्त्रा गणेशानां वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः उत्कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धिप्रदा मन्त्रा भवन्तु तत्प्रसादतः गणेशाय नमस्तुभ्यं हेरम्बायेकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं त्वमन्त्राणाम् उत्कीलनकरं परं यः पठिष्यति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम् एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर्मन्त्रजां सिद्धिमालभत् विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिं ते लेभिरे च प्रजापते एलः कीलकमाद्यं वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपूर्यां स भक्तराजो बभूवः शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्यतो गणेशदर्शनेनैव ज्योतिरूपो बभूवः दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शेव तन्मे वद कतूहलं पुण्यराशिः स्वयं साक्षान् नरकादीन् महामहते अपश्यच्च कथं सोऽपि पापि दर्शनयोग्यकान् मुदगल उवाच
विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा एतत्ते कथितं सर्वं मेलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम् दक्ष उवाच गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः मुद्गल उवाच कीलकेन विहीनाश्च मन्त्रा नैव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद विनियोगः ॐ अस्य श्रीगणेशकीलकस्य शिवऋषिः अनुष्टुप् श्रीगणपतिर्देवता ॐ गं योगाय स्वाहा ॐ गं बीजं विद्याशक्तिगणपतिप्रीत्यर्थे जपे विनियोगः छन्दरिष्यादिन्यासाश्च कुर्यादादौ तथा परान् एकाक्षरस्यैव दक्ष षडङ्गानाचरेत् सुधीः ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणीविहीनं च चतुर्भुजविराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते विद्यासमायुक्तं विभूतिभिरुपासितम् एवं ध्यात्वा गणेशानं मानसः पूजयेत् पृथक् पञ्चोपचारकैर्दक्ष ततो जपं समाचरेत् 21 वारं तु जपं कुर्यात् प्रजायते ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत् रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोऽस्तु ते यदा देवादयः सर्वे कुण्ठिता दैत्यपः कृताः तदा त्वं तान् निहत्य स्मां करोषि वीर्यसंयुतान् तथा मन्त्रा गणेशानां कुण्ठिताश्च दुरात्मभिः शापैश्च तान् वीर्यास्ते कुरुस्व त्वं नमो नमः शक्तयः कुण्ठितः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः स वीर्याश्च कृता विघ्नेश ते नमः चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्डे स्मरणेन कृतं च ते तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नपं स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशानां योगयुक्तानि ते नमः इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवेव विघ्नेशाय नमो नमः तथा मन्त्रा गणेशानां वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः उत्कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धिप्रदा मन्त्रा भवन्तु तत्प्रसादतः गणेशाय नमस्तुभ्यं हेरम्बाये कदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः
गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तु मन्त्राणाम् उत्कीलनकरं परं यः पठिष्यति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्त्रसमुद्भवाम् एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर्मन्त्रजां सिद्धिमालभत् विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिं ते लेभिरे च प्रजापते एलः कीलकमाद्यं वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपूर्यां स भक्तराजो बभूवः शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्यतो गणेशदर्शनेनैव ज्योतिरूपो बभूवः दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शेव तन्मे वद कतूहलं पुण्यराशिः स्वयं साक्षान् नरकादीन् महामहते अपश्यच्च कथं सोऽपि पापि दर्शनयोग्यकान् मुदगल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा एतत्ते कथितं सर्वं मेलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम्।